ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे। अथ तृतीयाध्यायस्य द्वितीयः पादः। कर्मण्यण् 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 ह्वावामश्च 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 आतोनुपसर्गे कः आतोनुपसर्गे कः आतोनुपसर्गे कः सुपिस्तः सुपिस्तः सुपिस्थः तुन्दशोकयोः परिमृजापनुदोः तुन्दशोकयोः परिमृजापनुदोः तुन्दशोकयोः परिमृजापनुदोः प्रेदाज्ञः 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 समीख्यः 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 गापोष्टक् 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 हरतेरनुद्यमनेच् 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 वयसि च वयसि च वयसि च आङिताच्छील्ये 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 अर्हः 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 स्तम्भकर्णयोरमिजपोः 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 शमिधातोः संज्ञायाम् शमिधातोः संज्ञायाम् शमिधातोः संज्ञायाम् अधिकरणे शेतेः अधिकरणे शेतेः अधिकरणे शेतेः चरेष्टः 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 भिक्षासेनादायेषु च भिक्षासेनादायेषु च भिक्षासेनादायेषु च पुरोग्रतोऽग्रेषु सर्तेः पुरोग्रतोऽग्रेषु सर्तेः पुरोग्रतोऽग्रेषु सर्तेः पूर्वे कर्तरि पूर्वे कर्तरि पूर्वे कर्तरि कृञो हेतुताच्छील्यानुलोम्येषु कृञो हेतुताच्छील्यानुलोम्येषु कृञो हेतुताच्छील्यानुलोम्येषु दिवा विभानिशा प्रभा भास्कारान्तानन्तादि बहुनान्दी किं लिपि लिबि बलि भक्ति कर्तृचित्रक्षेत्रसङ्ख्या जङ्घा बाह्वहर्यत्तद्धनुररुषु। दिवा विभा निशा प्रभा भास्करान्तानन्तादि बहुनान्दी किं लिपि लिबि बलि भक्ति कर्तृ क्षेत्र संख्या जङ्घा बाह्वहर्यत्तद्धनुररुषु। दिवा विभा निशा प्रभा भास्करान्तानन्तादि बहुनान्दी किं लिपि लिबि बलि भक्ति कर्तृ क्षेत्र संख्या जङ्घा बाह्वहर्यत्तद्धनुररुषु। कर्मणि भृतौ कर्मणि भृतौ कर्मणि भृतौ। न शब्दश्लोककलह गाथा वैरचाटुसूत्रमन्त्रपदेषु। न शब्दश्लोककलह गाथा वैरचाटुसूत्रमन्त्रपदेषु। न शब्दश्लोककलह गाथा वैरचाटुसूत्रमन्त्रपदेषु। स्तम्भशकृतोरिन् स्तम्भशकृतोरिन् स्तम्भशकृतोरिन्। हरतेर्धृतिनाथयोः पशौ हरतेर्धृतिनाथयोः पशौ हरतेर्धृतिनाथयोः पशौ। फले ग्रहिरात्मं भरिश्च फले ग्रहिरात्मं भरिश्च फले ग्रहिरात्मं भरिश्च। छन्दसि वनसनरक्षिमथां छन्दसि वनसनरक्षिमथां छन्दसि वनसनरक्षिमथां। ये जेः कश ये जेः कश ये जेः खश। नासिकास्तनयोर्ध्माधेटोः नासिकास्तनयोर्ध्माधेटोः नासिकास्तनयोर्ध्माधेटोः। नाडीमुष्ट्योश्च नाडीमुष्ट्योश्च नाडीमुष्ट्योश्च। उदिकूले रुजिवहोः उदिकूले रुजिवहोः उदिकूले रुजिवहोः। वहाभ्रेलिहः वहाभ्रेलिहः वहाभ्रेलिहः। परिमाणे पचः परिमाणे पचः परिमाणे पचः। मितनखे च मितनखे च मितनखे च। विध्वरुषोस्तुदः विध्वरुषोस्तुदः विध्वरुषोस्तुदः। असूर्यललाटयोर्दृशितपोः असूर्यललाटयोर्दृशितपोः असूर्यललाटयोर्दृशितपोः। उग्रं पश्येरं मदपाणिन्धमाश्च उग्रं पश्येरं मदपाणिन्धमाश्च उग्रं पश्येरं मदपाणिन्धमाश्च। प्रियवशे वदः खच प्रियवशे वदः खच। प्रियवशे वदः खच। द्विषत्परयोस्तापेः। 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 वाचियमो व्रते। वाचियमो व्रते। वाचियमो व्रते। पूसर्वयोर्दारिसहोः। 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 सर्वकूलाभ्रकरीषेषु कषः। सर्वकूलाभ्रकरीषेषु कषः। सर्वकूलाभ्रकरीषेषु कषः। मेघर्तिभयेषु कृञः। मेघर्तिभयेषु कृञः। मेघर्तिभयेषु कृञः। क्षेमप्रियमद्रेण्च। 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 आशिते भुवः करणभावयोः। आशिते भुवः करणभावयोः। आशिते भुवः करणभावयोः। संज्ञायां भृतृवृजिधारिसहितपिदमः। संज्ञायां भृतृवृजिधारिसहितपिदमः। संज्ञायां भृतृवृजिधारिसहितपिदमः। गमश्च। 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 अन्तात्यन्ताध्वदूरपारसर्वानन्तेषु डः। अन्तात्यन्ताध्वदूरपारसर्वानन्तेषु डः। अन्तात्यन्ताध्वदूरपारसर्वानन्तेषु डः। आशिशिहनः। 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 अपेक्लेशतमसोः। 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 कुमारशीर्षयोर्णिनिः। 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 लक्षणे जायापत्योष्टक्। लक्षणे जायापत्योष्टक्। लक्षणे जायापत्योष्टक्। अमनुष्यकर्तृके च। अमनुष्यकर्तृके च। अमनुष्यकर्तृके च। शक्तौ हस्तिकपाटयोः। शक्तौ हस्तिकपाटयोः। शक्तौ हस्तिकपाटयोः। पाणिघताडघौ शिल्पिनी। पाणिघताडघौ शिल्पिनी। पाणिघताडघौ शिल्पिनी। आढ्यसुभगस्थूलपलितनग्नान्धप्रियेषु च्व्यर्थेष्वच्वौ कृञः करणेख्युन्। आढ्यसुभगस्थूलपलितनग्नान्धप्रियेषु च्व्यर्थेष्वच्वौ कृञः करणे ख्युन्। आढ्यसुभगस्थूलपलितनग्नान्धप्रियेषु च्व्यर्थेष्वच्वौ कृञः करणे ख्युन्। कर्तरि भुवः खिष्णुच्कुखज्ञौ। कर्तरि भुवः खिष्णुच्कुकज्ञौ। कर्तरि भुवः किष्णुच्कुकज्ञौ। स्पृशोऽनुदके क्विन्। स्पृशोऽनुदके क्विन्। स्पृशोऽनुदके क्विन्। ऋत्विग्दधृक्स्रग्दिगुष्णिगञ्चुयुजिक्रुञ्चां च। ऋत्विग्दधृक्स्रग्दिगुष्णिगञ्चुयुजिक्रुञ्चां च। ऋत्विग्दधृक्स्रग्दिगुष्णिगञ्चुयुजिक्रुञ्चां च। त्यदादिषु दृशो नालोचने कञ्च। त्यदादिषु दृशो नालोचने कञ्च। त्यदादिषु दृशो नालोचने कञ्च। सत् सु द्विष द्रुह दुह युज विद भिद छिद जि नि राजामुपसर्गेऽपि क्विप्। सत् सु द्विष द्रुह दुह युज विद भिद छिद जि नि राजामुपसर्गेऽपि क्विप्। सत् सु द्विष द्रुह दुह युज विद भिद छिद जि नि राजामुपसर्गेऽपि क्विप्। भजोण्विः। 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 छन्दसि सहः। छन्दसि सहः। छन्दसि सहः। वहश्च। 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 कव्यपुरीषपुरीष्येषु ण्युट्। कव्यपुरीषपुरीष्येषु ण्युट्। कव्यपुरीषपुरीष्येषु ण्युट्। हव्येनन्तः पादम्। हव्येनन्तः पादम्। हव्येनन्तः पादम्। जनसन खन क्रमगमो विट्। जनसन खन क्रमगमो विट्। जनसन खन क्रमगमो विट्। अदोनन्ने। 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 क्रव्ये च। क्रव्ये च। क्रव्ये च। दुहः कब्घश्च। दुहः कब्घश्च। दुहः कब्घश्च। मन्त्रे श्वेतवहोक्थशष्पुरोडाशोण्मिन्। मन्त्रे श्वेतवहोक्थशष्पुरोडाशोण्मिन्। मन्त्रे श्वेतवहोक्थशष्पुरोडाशोण्मिन्। अवेयजः। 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 विजुपे छन्दसि। विजुपे छन्दसि। विजुपे छन्दसि। आतो मनिन्क्वनिब्वनिपश्च। आतो मनिन्क्वनिब्वनिपश्च। आतो मनिन्क्वनिब्वनिपश्च अन्येभ्योऽपि दृश्यन्ते। अन्येभ्योऽपि दृश्यन्ते। अन्येभ्योऽपि दृश्यन्ते। क्विप् च क्विप् च क्विप् च। स्तः कच स्तः कच स्तः कच। सुप्यजातौ निनिस्ताच्छिल्ये। सुप्यजातौ निनिस्ताच्छिल्ये। सुप्यजातौ निनिस्ताच्छिल्ये। कर्तर्युपमाने। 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 व्रते व्रते व्रते। बहुलमाभीक्ष्ण्ये। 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 मनः मनः मनः। आत्ममाने खश्च। आत्ममाने खश्च। आत्ममाने खश्च। भूते भूते भूते। करणे यजः। करणे यजः। करणे यजः। कर्मणि हनः। कर्मणि हनः। कर्मणि हनः। ब्रह्मभ्रूणवृत्रेषु क्विप्। ब्रह्मभ्रूणवृत्रेषु क्विप्। ब्रह्मभ्रूणवृत्रेषु क्विप्। बहुलं छन्दसि। बहुलं छन्दसि। बहुलं छन्दसि। सुकर्मपापमन्त्रपुण्येषु कृञः। सुकर्मपापमन्त्रपुण्येषु कृञः। सुकर्मपापमन्त्रपुण्येषु कृञः। सोमे सुञः। सोमे सुञः। सोमे सुञः। अग्नौ चेहे। अग्नौ चेहे। अग्नौ चेहे। कर्मण्यज्ञाख्यायाम्। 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 कर्मणि निर्विक्रियः। कर्मणि निर्विक्रियः। कर्मणि निर्विक्रियः। दृशेः क्वनिप्। दृशेः क्वनिप्। दृशेः क्वनिप्। राजनि युधि कृञः। राजनि युधि कृञः। राजनि युधि कृञः। सहे च। सहे च। सहे च। सप्तम्यां जनेर्डः। सप्तम्यां जनेर्डः। सप्तम्यां जनेर्डः। पञ्चम्यामजातौ। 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 उपसर्गे च संज्ञायाम्। उपसर्गे च संज्ञायाम्। उपसर्गे च संज्ञायाम्। अनौ कर्मणि। अनौ कर्मणि। अनौ कर्मणि। अन्येष्वपि दृश्यते। अन्येष्वपि दृश्यते। अन्येष्वपि दृश्यते। निष्ठां। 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 सुयजोर्ङ्वनिप्। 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 जीर्यतेरतृन्। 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 छन्दसि लिट्। छन्दसि लिट्। छन्दसि लिट्। लिटः कानज्वाम्। लिटः कानज्वाम्। लिटः कानज्वाम्। क्वसुश्च। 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 भाषायां सदवसश्रुवः। भाषायां सदवसश्रुवः। भाषायां सदवसश्रुवः। उपेयिवाननाश्वाननूचानश्च। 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 लुङ्। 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 अनद्यतने लङ्। अनद्यतने लङ्। अनद्यतने लङ्। अभिज्ञावचने लृट्। अभिज्ञावचने लृट्। अभिज्ञावचने लृट्। न यदि। न यदि। न यदि। विभाषा साकाङ्क्षे। विभाषा साकाङ्क्षे। विभाषा साकाङ्क्षे। परोक्षे लिट्। परोक्षे लिट्। परोक्षे लिट्। हशश्वतोर्लङ् च। हशश्वतोर्लङ् च। हशश्वतोर्लङ् च। प्रश्ने चासन्नकाले। प्रश्ने चासन्नकाले। प्रश्ने चासन्नकाले। लट्स्मीं। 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 अपरोक्षे च। अपरोक्षे च। अपरोक्षे च। ननौ पृष्ठप्रतिवचने। ननौ पृष्ठप्रतिवचने। ननौ पृष्ठप्रतिवचने। नन्वोर्विभाषा। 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 पुरिलुङ् चास्मे। पुरिलुङ् चास्मे। पुरिलुङ् चास्मे। वर्तमाने लट्। वर्तमाने लट्। वर्तमाने लट्। लटः शतृशानचावप्रथमा समानाधिकरणे। लटश्चतृशानचावप्रथमासमानाधिकरणे। लटश्चतृशानचावप्रथमासमानाधिकरणे। सम्बोधने च। सम्बोधने च। सम्बोधने च। लक्षणहेत्वोः क्रियायाः। लक्षणहेत्वोः क्रियायाः। लक्षणहेत्वोः क्रियायाः। तौ सत्। तौ सत्। तौ सत्। पुण्यजोषानन्। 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 ताच्छील्यवयोवचनशक्तिषु चानश्। ताच्छील्यवयोवचनशक्तिषु चानश्। ताच्छील्यवयोवचनशक्तिषु चानश्। इङ्धार्योशत्रकृच्छ्रिणी। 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 द्विषो मित्रे। द्विषो मित्रे। द्विषो मित्रे। सुञो यज्ञसंयोगे। सुञो यज्ञसंयोगे। सुञो यज्ञसंयोगे। अर्हः प्रशंसायाम्। अर्हः प्रशंसायाम्। अर्हः प्रशंसायाम्। आक्वेस्तच्छीलतद्धर्मतत्साधुकारिषु। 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 तृन्। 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 अलङ्कृञ् निराकृञ् प्रजनोत्पचोत्पतोन्मदरुच्यपत्रपवृतु वृधु सहचरयिष्णुच्। अलङ्कृञ् निराकृञ् प्रजनोत्पचोत्पतोन्मदरुच्यपत्रपवृतु वृधु सहचरयिष्णुच्। अलङ्कृञ् निराकृञ् प्रजनोत्पचोत्पतोन्मदरुच्यपत्रपवृतु वृधु सहचरयिष्णुच्। नेश्छन्दसीं। नेश्छन्दसीं। नेश्छन्दसी। भुवश्च। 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 ग्लाजिस्थश्चक्स्नुः। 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 त्रसि गृधि दृशि क्षिपेक्नुः। त्रसि गृधि दृशि क्षिपेक्नुः। त्रसि गृधि दृशि क्षिपेक्नुः। शमित्यष्टाभ्यो घिणुन्। शमित्यष्टाभ्यो घिणुन्। शमित्यष्टाभ्यो घिणुन्। संस्पृचानुरुधाङ्यमाङ्यसपरिसृसंसृज परिदेवि संज्वर परिक्षिप परिरट परिवद परिदह परिमुह दुष द्विष द्रुह दुह युजा क्रीड विविच त्यज रज भजाति चरापचरामुषाभ्याहनश्च। संस्पृजानुरुधाङ्यमाङ्यस परिसृ संसृज परिदेवि संज्वर परिक्षिप परिरट परिवद परिदह परिमुह दुष द्विष द्रुह दुह युजा क्रीड विविच त्यज रज भजाति चरापचरामुषाभ्याहनश्च। संस्पृचानुरुधाङ्यमाङ्यस परिसृ संसृज परिदेवि संज्वर परिक्षिप परिरट परिवद परिदह परिमुह दुष द्विष द्रुह दुह युजा क्रीड विविच त्यज रज भजाति चरापचरामुषाभ्याहनश्च। वौ कशलसकत्थस्त्रम्भः। वौ कशलसकत्थस्त्रम्भः। वौ कशलसकत्थस्त्रम्भः। अपेचलशः। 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 प्रेलपसृद्रुमथवदवसः। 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 निन्द हिंस क्लिश खाद विनाश परिक्षिप परिरट परिवादि व्याभाषासुञो उञ्। निन्द हिंस क्लिश खाद विनाश परिक्षिप परिरट परिवादि व्याभाषासुञो उञ्। निन्द हिंस क्लिश खाद विनाश परिक्षिप परिरट परिवादि व्याभाषासुञो उञ्। देवि कृशोश्चोपसर्गे। देवि कृशोश्चोपसर्गे। देवि कृशोश्चोपसर्गे। चलनशब्दार्थादकर्मकाद्युच्। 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 अनुदात्तेतश्च हलादेः। अनुदात्तेतश्च हलादेः। अनुदात्तेतश्च हलादेः। जुचङ्क्रम्यदन्द्रम्यसृगृधिज्वलशुचलशपतपदः। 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 क्रुधमण्डार्थेभ्यश्च। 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 नयः। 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 सूददीपदीक्षश्च। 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 लशपतपदस्थाभूवृषहनकमगम श्रुभ्य उकञ्। लशपतपदस्थाभूवृषहनकमगम श्रुभ्य उकञ्। लशपतपदस्थाभूवृषहनकमगम श्रुभ्य उकञ्। जल्पभिक्षकुट्टलुण्टवृङशाकन्। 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 प्रजोरिनिः। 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 जिदृक्षि विश्रीन्वमाव्यताभ्यमपरिभूप्रसूभ्यश्च। जिदृक्षि विश्रीन्वमाव्यताभ्यमपरिभूप्रसूभ्यश्च। जिदृक्षि विश्रीन्वमाव्यताभ्यमपरिभूप्रसूभ्यश्च। स्पृहि गृहि पति दयि निद्रा तन्द्रा श्रद्धाभ्य आलुच्। स्पृहि गृहि पति दयि निद्रा तन्द्रा श्रद्धाभ्य आलुच्। स्पृहि गृहि पति दयि निद्रा तन्द्रा श्रद्धाभ्य आलुच्। दाधेत्सि शदसदोरुः। दाधेत्सि शदसदोरुः। दाधेत्सि शदसदोरुः। सृघस्य धः क्मरच्। सृघस्य धः क्मरच्। सृघस्य धः क्मरच्। भञ्जभासमिदो घुरच्। भञ्जभासमिदो घुरच्। भञ्जभासमिदो घुरच्। विधिभिदिच्छिधेः कुरच्। विधिभिदिच्छिधेः कुरच्। विधिभिदिच्छिधेः कुरच्। इण्णश्जीसर्तिभ्यः क्वरप्। इण्णश्जीसर्तिभ्यः क्वरप्। इण्णश्जीसर्तिभ्यः क्वरप्। गत्वरश्च। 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 जागुरुकः। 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 यज जप दशाम्यङः। यज जप दशाम्यङः। यज जप दशाम्यङः। नमिकम्पि स्म्यजसकमहिंसदीपोरः। नमिकम्पि स्म्यजसकमहिंसदीपोरः। नमिकम्पि स्म्यजसकमहिंसदीपोरः। सनाशंसभिक्षवुः। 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 बिन्दुरिच्छुः। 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 क्याच्छन्दसीं। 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 आदृगमहनजनः किकिनौ लिच्छ। आदृगमहनजनः किकिनौ लिच्छ। आदृगमहनजनः किकिनौ लिच्छ। स्वपितृषोर्नजिङ्। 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 श्रुवन्द्योरारुः। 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 भियः क्रूक्लुकनौ। भियः क्रूक्लुकनौ। भियः क्रूक्लुकनौ। स्थेशभासपिसकसोवरच्। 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 यश्च यङः। यश्च यङः। यश्च यङः। भ्राजभासधुर्विद्युतोर्जिपृजुग्रावस्तुवः क्विप्। भ्राजभासधुर्विद्युतोर्जिपृजुग्रावस्तुवः क्विप्। भ्राजभासधुर्विद्युतोर्जिपृजुग्रावस्तुवः क्विप्। अन्येभ्योऽपि दृश्यते। अन्येभ्योऽपि दृश्यते। अन्येभ्योऽपि दृश्यते। भुवः संयान्तरयोः। भुवः संयान्तरयोः। भुवः संयान्तरयोः। विप्रसंभ्योऽड्वसंज्ञायाम्। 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 धः कर्मणि ष्ट्रन्। धः कर्मणि ष्ट्रन्। धः कर्मणि ष्ट्रन्। दाम्नि शसयूयुजस्तुतुदसीसि च मिह पतदशनहः करणे। दाम्नि शसयूयुजस्तुतुदसीसि च मिह पतदशनहः करणे। दाम्नि शसयूयुजस्तुतुदसीसि च मिह पतदशनहः करणे। हलसुकरयोः पुवः। हलसुकरयोः पुवः। हलसुकरयोः पुवः। अर्तिलुधुसुखनसहचरयित्रः। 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 पुवः संज्ञायाम्। पुवः संज्ञायाम्। पुवः संज्ञायाम्। कर्तरि चर्षि देवतयोः। कर्तरि चर्षि देवतयोः। कर्तरि चर्षि देवतयोः। नीतः तः। नीतः तः। नीतः तः। मतिबुद्धिपूजार्थेभ्यश्च। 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 इति अष्टाध्यायी सूत्रपाठे तृतीयाध्यायस्य द्वितीयः पादः। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे।